श्रीगुरुभ्यो नमः। हरिः ओम्। अथ पञ्चामृतस्नानमन्त्राः। अथ क्षीरस्नानम्। ॐ आप्यायस्व समेतु ते विश्वतः सोमवृष्णिजम् भवावादस्य सङ्गथे। क्षीरस्नानं समर्पयामि, शुद्धोदकेन स्नपयिष्ये। ॐ सद्यो जातं प्रपद्यामि, सद्यो जाताय वै नमो नमः। भवे भवे नाति भवे भवस्व मां, भवोद्भवाय नमः। शुद्धोदकस्नानं समर्पयामि। अथ दधिस्नानम्। ॐ दधिक्राव्णो अकालिशं जिष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरत्प्रण आयुगुंसितारिषत्। दधिस्नानं समर्पयामि। अथ शुद्धोदकस्नानम्। वामदेवाय नमो, ज्येष्ठाय नमः, श्रेष्ठाय नमो, रुद्राय नमः, कालाय नमः, कलविकरणाय नमो, बलविकरणाय नमो, बलाय नमो, बलप्रमथनाय नमः, सर्वभूतदमनाय नमो, मनोन्मनाय नमः। शुद्धोदकस्नानं समर्पयामि। अथ आद्यस्नानम्। ॐ शुक्रमसि ज्योतिरसि तेजोऽसि देवो वस्वभितोत्पुनात्वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः। आद्यस्नानं समर्पयामि। अथ शुद्धोदकस्नानम्। ॐ अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। शुद्धोदकस्नानं समर्पयामि।